अहं प्राणानन्दः प्रदत्तस्य विषयस्य रसोपरि किञ्चित् वक्तुकामः अस्मि। लौकिकव्यवहारे वाक्यं रसात्मकं काव्यम् इति सर्वत्र स्वीक्रियते। यदि रसात्मकं वाक्यं न भवति तदा पाठकानां श्रोतॄणां दर्शकानां मनसि आग्रहः न एव जायते पठितुं द्रष्टुं श्रोतुं वा। साहित्यस्य सार्थकता एव तत्रैव अस्ति यत्र रसात्मकता भवेत्। भवान् पश्यतु, रामायणं कियत् विशालम् अस्ति, चतुर्विंशति सहस्रश्लोकयुक्तं करुणरसस्य प्राधान्यतया तस्य महाकाव्यस्य सृष्टिरभवत्। अधुना यावत् प्रचलति साग्रहं सर्वत्र विभिन्नासु भाषासु विभिन्नभावै दृश्यसव्यरूपै रामायणस्य निराजना भवति, पूजा भवति, अभिनयः भवति, नीतिशास्त्राणां गन्ताघरः, नीतिशास्त्राणां भण्डारः, मुख्यरसस्य करुणत्वेन अपि अन्येषां रसाणां परिवेषणं तत्र सर्वत्र एव भवति। महाभारतमपि पश्येत् तथैव वीररसस्य प्राधान्यतया अपि अन्यत्र रसानामपि सन्तुलनं तत्र प्राप्यते। पाठकानां मनः, दर्शकानां मनः, शत्रूणां मनः स्वतः एव तत्र समागच्छति। यत्र जातिधर्मवर्णानां विचारः न भवति, मुस्लिमसम्प्रदायस्य जनाः अपि यदि महाभारतस्य अभिनयस्य समये विद्युत्प्रवाहस्य असुविधं भवति तदा सर्वे एव क्रोधेन प्रकम्पिताः भवन्ति, किमर्थम् एवम् अभवत्। अधुना रामायण सीरियल् चलति, महाभारतं सीरियल् चलति, किमर्थं विद्युत्प्रवाहाय एवम् असौविध्यं? सर्वे एव तद्भावभावितः सन्तः। साहित्यस्य रसं पिबन्ति, रसानां आस्वादनं कुर्वन्ति, तत्रैव काव्यस्य सार्थकता। यदा पाठकान् विषयकारकारितां कर्तुम् एव साहित्यं सम्भवति। आनन्दानुभूतिः एव रसः, तत्रैव आनन्दानाम् अनुभूतिः भवति, आनन्दस्य अनुभूतिः भवति। आनन्दानुभूतौ तारतम्यं भवतु नाम भवेत् नाम नास्ति चिन्ता, परन्तु आनन्दानुभूतिः एव, आनन्द अनुभूतिः एव रसस्य लक्ष्यम्। एष रसः अलौकिकं, ब्रह्मानन्दसहोदरः, यथा
ब्रह्मणः साक्षात्कार आनंदः प्राप्यते तथैव अनेन अपि प्राप्यते। काव्यानां लोकप्रियता कवीनां रचनाभिः भवति। कवयः कालञ्जयिनः भवन्ति अमररचनाः सर्जयित्वा। सत्यमेव केनापि महात्मना कथितं, साहित्यं समाजस्य दर्पणः, लिटरेचर् इस् द मिरर् आफ् सोसैटी। समाजस्य घटनाः साहित्ये एव प्रतिफलिता भवन्ति। यदि साहित्यं लोकानाम् आनन्दानुभूतये मार्गदर्शनाय च भवेत् तर्हि अस्य उद्देश्यं पूर्णं भवति। सम्यक्तया अस्माकं महान् आलङ्कारिकः विश्वनाथकविराजः उक्तवान्, वाक्यं रसात्मकं, वाक्यं रसात्मकं काव्यं, यत्र तत् काव्यमेव उत्कृष्टतमं भवति यत्र रसात्मकानि वाक्यानि स्युः। यस्य पठनेन पाठकः स्वतः तं प्रति आकृष्टाः भवन्ति, आरम्भः कुर्वन्ति, तस्यापि परिसमाप्तिं यावत् तेषां स्पृहा तद्वत् एव प्रचलति। केवलं रसः न एव आनन्दानुभूते सामान्यतया आनन्दानुभूते अत्र विभिन्नरसानाम् एव आनन्दः स्वीक्रियते। शृङ्गारस्य भवतु, वीरस्य भवतु, रौद्रस्य भवतु, यस्य कस्यापि विभिन्नानां रसानाम् एव नवरसानाम् आनन्दः अत्र अनुभूयते। अतः एतादृशस्य मधुरस्य रसस्य आस्वादनं पठनेनैव कर्तव्यम्। अतः एकेन नीतिकारेण उक्तम्, अहं विस्मरामि केन कथितम्, संसारविषवृक्षस्य द्वैव मधुरफले, काव्यरसामृतस्वादः सङ्गमः सज्जनैः सह। काव्यरसानाम् आस्वादनम् एव अमृतफलेन सह तुलितमस्ति। यथा अमृतफलं सुधामयम्, अमृतमयं, माधुर्यमयं भवति, बहु स्वादिष्टं भवति, तथैव काव्यं, काव्यानां पठनेन अव्यक्तम् आनन्दम् अनुभूयते। यः आनन्दः ब्रह्मानन्दसहोदरत्वेन एव वर्णितः अस्ति। समयानुसारम् आत्मनः संस्कारार्थम्, आत्मनः आनन्दार्थम्, आत्मनः आनन्दानुभूते साहित्यस्य पठनं कार्यम्, अन्येषाङ्गपि प्रेरणारूपेण मध्ये मध्ये एतादृशस्य अमृतफलस्य पठनाय, श्रवणाय, कथनाय अवसरः दीयते चेत् अत्युत्तमा सेवा इति मन्ये। नमो नमः।